इंद्रमवितारमिन्द्रगुं हवे हवेश हवगुं शूरमिन्द्रं राजशवदराज नमो भगवते रुद्राय ओम राज च मयस्कराय च नमः शिवाय च शिवतराय च ओम नमो भगवते यशिञ्चन्ददेवाः तदस्य छत्रगुं हविषाय जामाः ओम नमो भगवते रुद्राय ओम भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय शिवतराय च यामि ब्रह्मणा वन्दमानस्तदाशास्त्रमाणाय प्रमोषी नमः शम्भवे च मय भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय ओम नमो भगवते रुद्राय गं ओम वायुविद्भागेनासिकास्थाने रुद्राय नमः भूर्भुवस्सुवः ओम ते नमः शम्भवे च मय भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय शिवतराय च वयगुंसामृते तम मनस्तनोषविप्रदः प्रजावन्दोषीभिः द्रामी देवी शब्दास्वत्नीः नमः शम्भवे च मय भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय शिवतराय च ओम नमो भगवते रुद्राय देवो उत्तरदिक्पाले दुर्गस्थाने रुद्राय नमः ओम भूर्भुवस्सुवः ओम ह्रुं नमः शम्भवे च मय भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय शिवतराय च अनीशानन्दभूषाणो यथा वेदसामसत्पुरुषे रक्षता आयुर्लब्धस्वस्तये नमः शम्भवे च मय भवे च नमः दोषाः यस्सुन्दरेष्ठा ओम यं नमः शम्भवे च मय भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय शिवतराय च शिवनामसर्वाक्षराणि वेषणि यच्छारश्चर्मसत्पथाः नमः शम्भवे च मय भवे च